येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुत्तमं पाणिनिः व्याकरणसिद्धान्तकौमुदी इदानीं विभाषा सपूर्वस्य इति सूत्रं तस्य विवरणं चलति। तत्र पूर्वोक्तविषयः तस्य सैव विषयः पतिशब्दान्तः, परन्तु तत्र सपूर्वः पतिशब्दः अर्थात् तस्य पूर्वं किमपि पदं स्यात्। तादृशप्रातिपदिकस्य विकल्पेन नकारादेशः भवति इति उक्तम्। गृहस्य पतिः गृहपतिः इति प्रयोगः, एवमेव गृहपत्नी इत्यपि प्रयोगः, वैकल्पिकं रूपं। यथा नकारादेशे गृहपत्नी इति भवति, नकारादेश अभावपक्षे गृहपति इति रूपं भवति। अत्र अनुपसर्जनम् इति शब्दः अनुपसर्जनस्य इति अस्ति। तत्र आचार्यः कथयति अनुपसर्जनस्य इति इह उत्तरार्थम् अनुवर्तते। तथापि वस्तुतः अग्रिमसूत्रे अनुपसर्जनादित्यस्य अनुवृत्ति अस्ति। तदर्थम् अत्रापि अनुवृत्तम् अस्ति। एतत् अनुवृत्तम् अस्ति इति कृत्वा यदा पूर्ववत् अत्र पतिशब्दस्य विशेषणं नास्ति अनुपसर्जनस्य इति। इत्युक्ते अनुपसर्जनस्य पत्युः अन्वयः न भवेत्। ये को होस्ट जनाः कृपया एतत् सर्वं पश्यन्तु। अग्रे गच्छामः। तर्हि अनुपसर्जनस्य इति इह उत्तरार्थम् अनुवृत्तमपि न पत्युः विशेषणम् इति। तेन किं भवति? पत्युः विशेषणं न भवति, अनुपसर्जनस्य पत्युः इति। कारणं पतिशब्दः कुत्रचित् उपसर्जनं भवति, ततः अपि अयं नियमः भवति, नकारः विकल्पेन भवति। यदा बहुव्रीहि समासे दृढा, यदा तद् ह्यः चर्चितम् अस्माभिः, दृढः पतिः यस्याः सा इत्यर्थे बहुव्रीहि समासे तत्र पतिशब्दः गौणः इत्युक्ते उपसर्जनम् अस्ति। उपसर्जनम् अस्ति। यदि पतिशब्दस्य अनुपसर्जनस्य इति विशेषणं भवति तर्हि अनुपसर्जनस्य पत्युः इति भवति। अनुपसर्जनस्य पत्युः इत्युक्ते उपसर्जनस्य पतिशब्दस्य सपूर्वस्य अयं नियमः न भवति। तर्हि दृढपत्नी दृढपति इति प्रयोगः कथमस्ति इति प्रश्नः। यदि एवं पतिशब्दस्य पत्युः इत्यस्य विशेषणम् अनुपसर्जनस्य इति भवति तर्हि बहुव्रीहि समासे पतिशब्दः यत्र उपसर्जनं भवति, गौणं भवति, विशेषणं भवति, तत्र तु वैकल्पिकं रूपं न भवति इति कृत्वा आचार्यस्य कथनमस्ति अनुपसर्जनस्य इति पतिशब्दस्य विशेषणं नास्ति, तदन्तस्य विशेषणम् अस्ति इति। इदानीं दृढपत्नी इति शब्दः अथवा दृढपति इति शब्दः यदि तस्मात् अन्यः विषयः भवति तर्हि तद् यत्र उपसर्जनं भवति ततः
अयं नियमः न भवति इति आशयः। तत्र तदन्तस्य तत्र किं भवति, तदन्तस्य अनुपसर्जनत्वम् इति अनुपसर्जनस्य इति विशेषणम् अस्ति इति ह्यः मया विवृतं। तदेव पुनरपि एकवारं मया पुनस्मारणं कारितवान्। तत्र अत्र अनुपसर्जनस्य इति शब्दस्य अन्वयः सपूर्वस्य पत्युः इत्यनेन सह नास्ति। पतिशब्दः यस्य अन्ते भवति तस्मात् भवति इत्यर्थः। अर्थात् गृहपति इति शब्दः यत्र कुत्रापि उपसर्जनं भवति, यदा गृहपतिः अस्यां नगर्याम् अस्ति इत्यर्थे यदा नगर्याः इति प्रयोगं करोति इति चिन्तयतु, नगरस्य विशेषणं करोति, ग्रामस्य विशेषणं करोति इति चिन्तयतु। अर्थात् अत्र दृढपतयः अस्मिन् ग्रामे सन्ति इति दृढपतिः, तत्र पत्नी इति न भवति, कारणं तत्र तद् उपसर्जनं भवति इति विशेषणं भवति इत्यर्थः। तावदेव तत्र वक्तव्यमस्ति। एतदेव अनुपसर्जनस्य इह उत्तरार्थमनुवृत्तमपि न पत्युः विशेषणं किन्तु तदन्तस्य इति। तेन किं भवति, कः लाभः कः, तेन बहुव्रीहौ अपि अयं नकारादेशः वैकल्पिकः भवति इत्यर्थः। तेन कारणेन दृढः पतिः यस्याः सा इत्यर्थे दृढपत्नी इति प्रयोगः अपि अस्ति, दृढपति इति प्रयोगः अपि अस्ति। अनुपसर्जनस्य इति पत्युः इत्यस्य विशेषणं यदि अभविष्यत् तर्हि किं न भवति, इदानीं तत्र नकारस्य वैकल्पिकं रूपं न भवति, तत्र दृढपति इत्येव रूपं भवति, दृढपत्नी इति रूपं न भवति स्म इति एतावदुक्त्वा वयम् अहं पश्यामि वयम् अग्रे गच्छामः। एतावत् विषयः अवगतः स्यात् इति मन्ये। अग्रे गच्छामः वयम्। रैट्। अग्रिमः विषयः तत्र वृषलपत्नी इति प्रयोगः। वृषलपत्नी वृषलपति इति प्रयोगः। तत्र एकः प्रश्नः एषः, पत्नी इति शब्दः यज्ञसंयोगे इति उक्तम्। पत्नी इति शब्दस्य यज्ञसंयोगे इति अस्माभिः दृष्टम्। वृषलः इत्युक्ते शूद्रः इत्यर्थः। तर्हि वृषलस्य यज्ञाधिकारः नास्ति। यदि वृषलस्य यज्ञाधिकारः नास्ति तर्हि यज्ञसंयोगः नास्ति तत्र। यदि यज्ञसंयोगः नास्ति तर्हि कथं वृषलपत्नी इति प्रयोगः भवति। यत्र यज्ञसंयोगः भवति तत्रैव नकारादेशः भवति। यदा वसिष्ठस्य पत्नी इति तत्कर्तृकस्य यज्ञस्य फलभोक्त्री इत्यर्थः। अत्र यज्ञ एव नास्ति, यज्ञाधिकारः एव नास्ति, तर्हि यज्ञस्य फलभोक्तृत्वं नास्ति। यज्ञस्य फलभोक्तृत्वं नास्ति तर्हि कथं तत्र पत्नी इति प्रयोगः भवति, वृषलस्य पत्नी इति कथं प्रयोगः भवति इति प्रश्नः। कारणम् अन्येषां वर्णानां यज्ञाधिकारः अस्ति, वृषलस्य यज्ञाधिकारः नास्ति। तर्हि पत्नी इति प्रयोगः कथं भवति इति प्रश्ने सति तत्र तथा नास्ति। तत्र किं करणीयं, तत्र किं चिन्तनीयमस्ति, तत्र वृषलस्य पत्नी इत्यत्र किमस्ति, तत्र पत्नी अत्र अथ वृषलस्य पत्नी इति प्रयोगे, वृषलपत्नी इति प्रयोगे, अनन्तरं वृषलस्य पत्नी इति प्रयोगे, वृषलस्य पत्नी वृषलपत्नी वृषलपति इति प्रयोगः अस्ति। अथ वृषलस्य पत्नी इति व्यस्ते कथम् इति चेत् इति विवरणस्य आरम्भः। अथ वृषलस्य पत्नी इत्यत्र व्यस्ते कथं, वृषलस्य पत्नी इति प्रयोगः एव कथं भवति इति प्रश्नः। व्यस्ते समासे तु वृषलपति वृषलपत्नी इति उक्तं सपूर्वस्य इति नियमं स्वीकृत्य, परन्तु प्रश्नः वृषलस्य पत्नी इति व्यस्ते कथम् इति, कथं भवति वृषलस्य पत्नी इति प्रयोगः कथं भवति व्यस्ते इति प्रश्नः।
तर्हि तथा नास्ति। तत्र किमस्ति, पत्नीव पत्नी इत्युपचारात् इति तस्य उत्तरम्। पत्नी इति तत्र किमस्ति, पत्नी इव व्यवहरति इति। यदा अन्येषां पत्न्यः यथा व्यवहरन्ति तथा वृषलस्य पत्नी अपि व्यवहरति इति कृत्वा तत्र किं भवति, तदेव उक्तं, पत्नी इव। अन्येषां तत्र पत्नी अस्ति खलु, तर्हि तद्वत् इत्यर्थः। तद्वत् तत्र एतस्य प्रयोगः भवति इति। पत्युर्नो यज्ञसंयोगे इति अस्ति, परन्तु अत्र एतेन किं करणीयमस्ति, तत्र पाणिग्रहणादिकं सर्वं भवत्येव। पाणिग्रहणादिकं सर्वं भवत्येव, पत्नी इव। वृषलस्यापि तत्सर्वम् अस्ति। पाणिग्रहणस्य आधारेण तत्र लक्षणावृत्तिं स्वीकृत्य इति, लक्षणावृत्तिं स्वीकृत्य तत्र किं करणीयं, वृषलस्य पत्नी इति प्रयोगस्य साधुत्वं तत्र करोति। पति पत्नी इव, पत्नी इति उपचारात्। उपचारात् इत्युक्ते लक्षणावृत्त्या इत्यर्थः। उपचारः नाम लक्षणावृत्ति, लक्षणया इत्यर्थः। उपचारात् लक्षणया तथा स्वीकरणीयम् इत्यर्थः। अर्थात् तत्र त्रैवर्णिकानां यज्ञादि अधिकारः वृषलस्य नास्ति, परन्तु पाणिग्रहणादिकं तु अस्ति एव, विवाहादिकं तु अस्ति एव। तेन तत् स्वीकृत्य लक्षणया किं करणीयं, वृषलस्य स्त्री इत्यर्थे वृषलस्य पत्नी इति प्रयोगः योग्यः इति कारणेन तत्र नित्यं तत्र नत्वं भवति। यदि एकं लाक्षणिकप्रयोगः, तदनन्तरं तत्र अनेन सूत्रेण, सपूर्वस्य सूत्रेण तत्र किं भवति, अनेन सूत्रेण अत्र वैकल्पिकं तद्भवति इति एकः पक्षः, अर्थात् लक्षणया, लक्षणावृत्तिः। द्वितीयः पक्षः आचारक्विपन्तात् कर्तरि क्विप् इति। तत्र एवमस्ति, तत्र किमस्ति, पत्नी इव आचरति इति आचारार्थे क्विप् प्रत्ययः। आचारक्विप्, पत्नी इव आचरति इति द्वितीयः पक्षः आचारार्थे। तत्र किमस्ति, यदि लाक्षणिकप्रयोगं भवन्तः न इच्छन्ति, तन्न अङ्गीकुर्वन्ति चेत् तत्र किं करणीयं भवति, तत्र एवमस्ति, तत्र कर्तृर्थे किप् प्रत्ययः, तत्र किप् प्रत्ययः भूत्वा पत्नी इति शब्दः भवति। अस्मिश्च पक्षे तत्र एवमस्ति, तत्र एक वैशिष्ट्यं नाम, अयं शब्दः धातुचः शब्दः भवति। धातुजः शब्दः भवति इति कृत्वा, धातुजः शब्दः भवति इति कृत्वा तत्र किं भवति, अचिष्णु धातु भ्रुवां योर्यङ् वङौ इति सूत्रेण तत्र इयङ् आदेशः भवति। तेन किं भवति, पत्न्यौ पत्न्यः इति तत्र प्रयोगः भवति द्विवचने। अचिष्णु धातु भ्रुवां इति पत्न्यौ पत्न्यः इति इयङ् आदेशः भवति। परन्तु एतत् सर्वं सिद्धान्तकौमुदीकारस्य पक्षः इति अस्ति इति। परन्तु एतं पक्षं भाष्ये प्रत्याख्यातमस्ति। भाष्यकारेण निषेधः कृतः अस्ति एतेषाम् एतत् सर्वम्। अर्थात् एतद् आचारक्विप् इत्यादि विषयकं यदस्ति तद् भाष्यकारेण तत्र एतत् कृतमस्ति। इत्युक्ते किं वदति, तद् निषिद्धमस्ति इति, तावदेव अस्य विषयः। सपूर्वस्य किम् इति एक दलप्रयोजनं। तत्र सूत्रे सपूर्वस्य इति पदस्य कः लाभः, किं प्रयोजनम् इति प्रश्नः। विभाषा सपूर्वस्य इति अस्ति खलु, तर्हि तस्य किं प्रयोजनम् इति प्रश्नः। तर्हि तस्य उत्तरमस्ति, तत्र यदा सपूर्वस्य यदि नास्ति तर्हि किं भवति, तर्हि यदा पश्यतु, गवां पतिः स्त्री इति अस्ति प्रयोगः। यदा तत्र एवमस्ति, सपूर्वस्य इत्यस्य कः लाभः इति, तत्र गवां पतिः स्त्री, अत्र अन्यः कोऽपि शब्दः नास्ति। गवां पतिः इति अस्ति। अत्र गवां पतिः इत्यत्र पतिशब्दस्य
पूर्वं तत्र सामासिकं किमपि नास्ति इति कृत्वा तत्र किं नास्ति, तत्र तत्र किं नास्ति, सपूर्वत्वं नास्ति। गवां पतिः स्त्री इति अस्ति तत्र, परन्तु किं नास्ति तत्र, पूर्वत्वं नास्ति, सपूर्वत्वं नास्ति। तेन कारणेन गवां पत्नी इति प्रयोगः न भवति, अथवा वैकल्पिकं तत्र उभयरूपमपि न भवति इति तावत् उक्त्वा वयम् अग्रे गच्छामः। एतावदेव अस्ति विवरणमत्र। गवां पतिः स्वामिनी रक्षित्री वा इत्यर्थः। गवां पतिः स्त्री इति स्त्रीलिङ्गम् अस्ति इति दर्शयितुं गवां पतिः, कारण पतिः इति पुल्लिङ्गेपि अस्ति खलु, तेन कारणेन गवां पतिः अर्थात् गवां स्वामिनी रक्षित्री इत्यर्थे तत्र पतिशब्दात् पूर्वं कोऽपि शब्दः नास्ति इति कृत्वा तत्र किं भवति, पूर्वं शब्दः अस्ति परन्तु समासिकं तथा नास्ति, सपूर्वत्वं नास्ति। तेन कारणेन तत्र अयं नियमः न भवति। इत्युक्ते तत्र गवां स्वामिनी इत्यत्र गवां पत्नी इति प्रयोगः न भवति, तत्र गवां पतिः इत्येव भवति। अन्यथा भूपति इति भुवः पतिः इत्यादि प्रयोगः भवति खलु, तत्र एतादृशशब्दान् भवन्तः जानन्ति। तत्र यदा स्वामिनी इत्यर्थे पतिः इत्येव प्रयोगः भवति। यदा गवां पतिः, गवां स्वामिनी, गवां पतिः, गवां रक्षित्री इत्यर्थे इति भवति। असमस्तत्वम् अस्ति, तत्र समस्तपदत्वं नास्ति। समस्तपदम् अस्ति चेत् भवति, गोपति इति करोति चेत् भवति, गोपत्नी अपि भवति, कारण समासः तदेव भवति। असमस्तत्वात् गवाम् इत्यस्य न पूर्वावयवत्वम् इति भावः इति। पूर्वावयव इति पूर्वावयवत्वं, सपूर्वत्वं न भवति। समस्ते भवति, असमस्ते न भवति। यत्र समासः भवति गवां पतिः इति यदि समासः भवति तत्र किं भवति, तस्य किं यदा एवं समुदायः भवति तत्र तु भवति। अस्तु, इदानीं तावदेव वक्तव्यमस्ति। इदानीं वयम् अग्रे गच्छामः। अग्रिमः शब्दः, अग्रिमं सूत्रम्, इदानीं तत् सूत्रं समाप्तम्। अग्रिमं सूत्रं नित्यं सपत्न्यादिषु इति सूत्रं। नित्यं सपत्न्यादिषु इति। एकक्षणं, तत्र सपत्न्यादि इति आदिशब्दः योजितः अस्ति। तत्र आदिशब्देन तत्र गणः अस्ति, गणः सूचितः अस्ति। तत्र किमस्ति, नित्यं सपत्नी आदिषु इति। तत्र सपत्न्यादिगणः इति तु न भवति, समानादिगणः इति अस्ति वस्तुतः। कारणं तत्र तद् किञ्चित् विशेष कार्यनिमित्तं तत्र तथा दत्तमस्ति। अहं वदामि, इतः पश्य, समानशब्दं पश्यामः। पश्यतु, समानादिः इति गणः भवति, समानादिः इति। तत्र समान, वीर, एक, पिण्ड, श्व, शिरी, भ्रातृ, भद्र, पुत्र इति एते शब्दाः भवन्ति। तर्हि समानः पतिः यस्याः इति, अर्थात् एका अस्ति पतिः, यदा दशरथः, दशरथस्य सपत्न्यः सन्ति, तिस्रः पत्न्यः, तर्हि सपत्नी इति। अर्थात् पतिः, समानः पतिः यस्याः सा इत्यर्थे वस्तुतः समानपत्नी इति शब्दः भवेत्, समानपत्नी इति शब्दः भवेत्, परन्तु आचार्यः सपत्नी इति दर्शितवान्। तत्र तस्य आशयः समानशब्दस्य, समान इत्यस्य स इति निपात्यते, तद् दर्शयितुमेव
अन्यथा अन्यथा नित्यं समानादिषु इति सूत्रं करणीयमासीत्। समानादिगणे पठितशब्देभ्यः किं भवति इति अस्ति, नित्यं नकारादेशः भवति इति सूत्रस्य अर्थः। समानादि पूर्वपदं, समानादि पूर्वपदम् इत्युक्ते समाना, एका, वीर इत्यादि पूर्वपदम्, उत्तरपदं पतिशब्दः। तस्मात् नित्यं किं भवति, नकारादेशः, नीपु प्रत्ययश्च भवति। नकारादेशः अपि भवति, सपत्न्यादिषु नित्यं नः इति उक्तम्। नित्यं नः इति तत्र उभयमपि भवति, नकार आदेशः अपि भवति, तत्र पुनः तत्र नीपु प्रत्ययः अपि भवति। प्रथमशब्दे सपत्नी इत्यत्र किमस्ति, समानः इति शब्दस्य, समानशब्दस्य स इति तत्र किं करोति, तत्र निपात्यते इत्यर्थः। एतावद् विवरणम् अस्ति तत्र। इदानीं पश्यामः। नित्यं सपत्न्यादिषु, पत्युः इति अनुवर्तते, न इति अनुवर्तते अनुपसर्जनात्। सपत्न्यादिषु नित्यं पत्युः नकारादेशः भवति, नीप् तु लभ्यते एव इति उक्तम्। पूर्वसूत्रेण सपूर्वस्य किम् आसीत्, तत्र पूर्वसूत्रेण किम् अस्ति, वैकल्पिकविधिः अस्ति। पतिशब्दात् वैकल्पिक, सपूर्वस्य विकल्पेन नकारादेशः। अत्रापि सपूर्वत्वम् अस्ति, परन्तु एतेभ्यः शब्देभ्यः सपूर्वत्वे अपि तत्र किं भवति, तत्र नित्यं किं नकारादेशः भवति, नित्यं नकारादेशः इति आशयः। नित्यग्रहण स्पष्टार्थम् इति अस्ति। समानः पतिः, तत्र पश्यतु, समानः पतिः अस्याः सपत्नी, एकपत्नी, तत्र समानादिष्विति वक्तव्ये समानस्य स्वभावार्थं वचनम् इति उक्तं। तद् महत्वपूर्णं। तत्र किम् उक्तं, तत्र समानादिषु इति वक्तव्यमासीत्, समानादिषु इति वक्तव्यमासीत्। कारणं तत्र गणस्य आरम्भ प्रथमशब्दः समानशब्दः, गणे प्रथमशब्दः समानशब्दः, तर्हि समानादिषु इति करणीयमासीत्, नित्यं समानादिषु इति वक्तव्यमासीत् प्रथमशब्देन सह, परन्तु नित्यं सपत्न्यादिषु इति प्रयोगः। तर्हि आचार्यस्य प्रयोगस्य विशेष उद्देशः अस्ति। तत् किम् इत्युक्ते तत्र समानस्य स्वभावार्थं वचनम् इति उक्तं। तत्र सपत्न्यादिषु इति वचनं किमर्थं, समान इति शब्दस्य स्थाने स्वभावः निपात्यते, स इति निपात्यते। तर्हि तत्र एवमस्ति, पश्यतु, समान पति इति भवति, समानपति इति भवति चेत् अनेन सूत्रेण विषयत्रयं भवति। अत्र एकं तु समानशब्दस्य स्थाने किं भवति, स इति निपातः, पति इत्यस्य इकारस्य स्थाने नकारादेशः नित्यं, तदनन्तरं नीपु प्रत्ययः। विषयत्रयम् अत्र अस्ति। समानशब्दस्य स इति भावः निपात्यते, समानशब्दस्य स्थाने स इति भवति। पतिशब्दस्य इकारस्य स्थाने नकारादेशः भवति, नित्यं, तदनन्तरं नीपु प्रत्ययः अपि भवति। तर्हि सपत्न इति भवति। नीपु भवति, ऋन्नेभ्यो नीपु भवन्तः जानन्ति। तर्हि स पत्नी इति तत्र प्रातिपदिकं भवति। सपत्नी इति प्रातिपदिकात् प्रथमा एकवचने सुप्रत्यये, तस्य पुनः हल्न्याभ्यो
दीर्घासुतिस्य अपृक्तं हल इति सूत्रेण तस्य लोपे किं भवति तत्र सपत्नी इति रूपं भवति सपत्नी इति रूपं। स्पष्टमस्ति पश्यामः पूर्वविकल्प अपवादः इति उक्तं तद्मया उक्तम् अत्र वैकल्पिकप्राप्तिः अस्ति अस्मिन् अनेन सूत्रेण सपूर्वस्य विभाषा सपूर्वस्य इति सूत्रेण विकल्पेन नकारादेशः भवति अत्र अत्र तु तस्य अपवादः समानस्य स्वभावोऽपि निपात्यते तदपि उक्तं समानः पतिः यस्याः सा सपत्नी इति प्रथमम् उदाहरणम् एकः पतिः यस्याः सा इति विग्रहवाक्यम् एकपत्नी इति प्रयोगः एकपत्नी एकः पतिः यस्याः सा पुनः अपरशब्दः अस्ति वीरः पतिः यस्याः सा इति वीरपत्नी इति प्रयोगः वीरपत्नी इति वीरः पतिः यस्याः सा इत्यर्थे वीरपत्नी इति प्रयोगः भवति एवम् अस्ति तावदेव एतस्य विषये चर्चनीयमस्ति भवतः इदानीं रूपसिद्धिं भवन्तः जानन्ति अग्रिमं सूत्रं पूतक्रतोरै च पूतक्रतोः ऐ च पूतक्रतोरै च इति अस्ति तत्र सूत्रस्य एतस्य सूत्रस्य विवरणं समाप्तम् अग्रे पूतक्रतोः पूतक्रत इति सामासिकः शब्दः पूतक्रतुः इति वदति पूतक्रतुः इति पूतः क्रतुः येन सह पूतः क्रतुः इति यज्ञः पूतः इति पवित्रं पूतः पवित्रः जातः क्रतुः येन केनापि सह पूतः क्रतुः येन सह पूतक्रतुः इति शब्दः पूतक्रतुः इति शब्दः पूतक्रतुः तस्य स्त्रियां पूतक्रतुशब्दात् स्त्रियां स्त्रीत्वविवक्षायां तत्र किं भवति पूतक्रतोः ऐ प्रथमा ऐ इति प्रथमा एकवचनम् ऐ च तत्र ऐ इति लुप्तप्रथमान्त शब्दः तत्र एवमस्ति पूतक्रतुशब्दात् स्त्रीत्वविवक्षायाम् ऐ इति अन्तादेशः भवति ते तस्मात् ङीपु प्रत्ययः अपि भवति इति अस्ति अस्य स्त्रियाम् ऐ आदेशः ङीप् वा स्यात् इति सिद्धान्तकौमुदी तत्र एवमस्ति पूतक्रतुशब्दस्य स्त्रियाम् ऐकारश्च अन्तादेशः भवति ङीप् प्रत्ययः च इति सूत्रार्थः पूतक्रतु इति शब्दः तस्मात् तत्र प्रकृतेः ऐकारादे अन्तादेशः स्त्रीत्वविवक्षायां तत्र एवमस्ति ङीप् च स्यात् इति उक्तम् एतं शब्दं वयं प्रथमं पश्यामः तदनन्तरं पुनः तत्र एकं वार्तिकमपि अस्ति तत् पश्यामः चिन्ता नास्ति अयं शब्दः कथमस्ति मूलशब्दः कः शब्दः अस्ति पूतक्रतु इति शब्दः पूतक्रतुः तर्हि पूतक्रतु इति प्रातिपदिकं तस्मात् स्त्रीत्वविवक्षा स्त्रीत्वविवक्षायाम् अत्र विषयद्वयं भवति तत्र पूतक्रतोः स्त्री इत्यर्थे पूतक्रतुशब्दात् ऐकारान्तादेशः भवति ऐकारान्तादेशः भवति चेत् पूतक्रतै इति भवति तेन सह ङीप् प्रत्ययः अपि भवति
पूतक्रतै अ इ इति भवति ङीपु प्रत्ययः। विषयद्वयम् उक्तमत्र वयं स्मरामः। किं किं भवति इति उक्तम्, अस्य स्त्रियाम् ऐ आदेशः ङीप् च इति उक्तम्। अस्य स्त्रियाम् ऐ आदेशः ङीप् च उभयमपि कृतमस्माभिः। ऐ आदेशः ङीपु प्रत्ययः। तर्हि किं भवति, ऐकारस्य स्थाने तत्र आयादेशः भवति, एचोयवायावः। तर्हि पूतक्रताय इति भवति। पूतक्रताय, पूतक्रताय इ इति भवति आयादेशे। मिलित्वा पूतक्रतायि इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययस्य हल्ङ्यातिलोभे तत्र पूतक्रतायि इति रूपं भवति। पूतक्रतायि इत्युक्ते पूतः क्रतुः येन सह इति पूतक्रतुशब्दः। तस्मात् स्त्री संयोगः पुं संयोगेन पुंयोगेन तस्य स्त्री इत्यर्थे पूतक्रतायि इति रूपमस्ति। तर्हि अत्र सूत्रत्रयं सामान्यतः पुंयोगे इष्यते इति उक्तं। त्रिसूत्री पुंयोग एव इष्यते इति एकं वार्तिकमस्ति। तत्र किमस्ति, इयं त्रिसूत्री पुंयोग एव इष्यते। साक्षात् यदा पूतः क्रतुः यया इति साक्षात् स्त्रीलिङ्गं करोति। पूर्वं किमुक्तं, पूतः क्रतुः येन सह पूतक्रतुः तस्य स्त्री इत्यर्थे पुंयोगेन अहं पूर्वम् उक्तवान् मास्टर् मास्टरिन् इव, तदिदं पूर्वम् अहं यदा उक्तवान् तद्वत् पूतक्रतुः एकः अस्ति, तस्य पत्नी अथवा तस्य स्त्री इत्यर्थे पूतक्रतायि इति भवति। परन्तु या महिला एव स्वयं क्रतुं पूतं करोति इति चिन्तयतु, पूतक्रतोः पत्नी न, सा स्वयं करोति, तर्हि अत्र अयं नियमः नास्ति। अत्र नियमः केवलं पुंयोगे एव भवति इति। सूत्रत्रये अपि कुत्र कुत्र एतत् पूर्वोक्तसूत्रेषु अपि किं किं सूत्रत्रयी इति उक्तं, तत्र पुंयोगकारणेनैव भवति इत्यर्थः। तर्हि पूर्वसूत्राणि अपि, पूर्वसूत्राणि इत्युक्ते एतत् सर्वं किं त्रिसूत्रत्वं, किम् एतत् नित्यं सपत्न्यादिषु, अनन्तरम् एतत् किं विभाषा सपूर्वस्य इति एतादृश एतेषां सर्वेषामपि पुंयोगे एतदेव इयं त्रिसूत्री इति उच्यते। तत्र एतेषां विषये यत्र पुंयोगः भवति तत्रैव अयं नियमः भवति। यदा पश्यतु, तस्य प्रत्युदाहरणं पश्यतु, यया तु क्रतवः पूताः स्यात्, या तु क्रतवः पूताः स्यात्, अर्थात् तत्र काचित् एका, तस्याः द्वारा पूताः क्रतवः, यज्ञाः पवित्राः जाताः महिळया स्त्रिया, तर्हि तत्र पूतक्रतायि इति प्रयोगः न भवति। किमर्थं, तत्र सा साक्षात् करोति, तत्र पूतक्रतोः पत्नीत्वं नास्ति, स्त्रीत्वं नास्ति, तत्र पुंयोगः नास्ति। तेन कारणेन तत्र पूतक्रतुः इत्येव सा, तस्याः तु पूतक्रतायि इति प्रयोगः न भवति इति आशयः। पूतक्रतायि इति प्रयोगः न भवति। विषयः स्पष्टः जातः। अग्रे गन्तुं शक्नुमः वयं। तर्हि अयं प्रयोगः त्रयाणामपि सूत्राणां विषयः पुंयोगे एव भवति इति आशयः, अन्यत्र न भवति। अग्रिमं सूत्रम् एतदभवत्। अग्रिमं सूत्रम्
वृषाकपि अग्नि कुसित कुसिदानाम् उदात्तः इति अग्रिमं सूत्रम्। वृषाकपि वृषाकप्यग्निकुसित कुसिदानाम् उदात्तः इति सूत्रम्। तत्र के शब्दाः सन्ति? वृषाकपि अग्नि कुसित कुसिद षष्ठी बहुवचनम् एतेषां द्वन्द्व समासः। षष्ठी बहुवचनम् एतेषां शब्दानाम् इत्यर्थः। उदात्तः इति शब्दः प्रथमा एकवचनम्। वृषाकप्यग्निकुसितकुसिदानामुदात्तः वृषाकप्यग्निकुसितकुसिदानामुदात्तः। ऐ इति अनुवर्तते। पूर्वसूत्राद ऐ इति पूतक्रतोरै च इति सूत्राद ऐ इति अनुवर्तते। अनन्तरम् अनुपसर्जनात् इति अस्ति। प्रत्ययः परश्च आद्युदात्तश्च इत्यादि यत् पूर्वं स्त्रियाम् इत्यादि अधिकाराः तु भवन्ति एव। तत्सर्वं यथा पूर्वम् उक्तं तत्सर्वं तत्र यथा पूर्वं भवति। येषाम् इत्युक्ते एतेषां शब्दानां वृषाकपि अग्नि कुसित कुसिदानाम् इति एकस्य शब्दस्य वयं पश्यामः। अनन्तरं प्रथमम् एतत् पश्यामः। वृषाकपि वृषः कपिः यस्य सः इति वृषाकपि इति प्रयोगः। वृषाकपि इति प्रयोगः वस्तुतः कथमस्ति? अमरकोशे तत्र हरिहरौ तत्र एतस्मिन् अर्थे तत्र प्रयुज्यते। अर्थात् तत्र वृषाकपि वृषाकपि हरविष्णु वृषाकपि हरविष्णु वृषाकपि इति अमरकोशे प्रयोगः अस्ति। हर अनन्तरं विष्णु इत्यर्थे वृषाकपि इति प्रयोगः। तर्हि तेषां वृषाकपि इत्यस्य स्त्री वृषाकपि इत्यस्य स्त्री इत्यर्थे वृषाकपायी इति प्रयोगः भवति। इत्युक्ते किं भवति? लक्ष्मी पार्वती च। वृषकपि इत्युक्ते हरि हरः तथा विष्णु हरविष्णु। तर्हि वृषाकपायी इत्युक्ते हरस्य पत्नी। अनन्तरं तत्र किमस्ति? शिव यदा यदा गौरी अनन्तरं श्री इति श्रीगौर्यौ इति तत्र अमरकोशे वृषाकपायी श्रीगौर्यौ वृषाकपायी श्रीगौर्यौ इति अमरकोशे अस्ति। वृषाकपायी श्रीगौर्यौ इति वृषा इत्युक्ते श्री वृषा इत्युक्ते गौरी। यदा वृषाकपि इति अस्ति खलु, वृषा इति शिवः अस्ति, तर्हि तस्य पत्नी गौरी। कपि इति इति विष्णुः, तर्हि तस्य श्री लक्ष्मी इति तत्र अमरकोशे तत् प्रतिपादितम् अस्ति। तर्हि एतेभ्यः शब्देभ्यः सूत्रार्थः कथं भवति? वृषाकपि अग्नि कुसित कुसिदानाम् एतेषां शब्दानां तत्र किं भवति? येषाम् उदात्त ऐ आदेशः अस्ति। वृषाकप्यादीनाम् उदात्त ऐकारादेशः भवति। तत् स्वरनिमित्तम् अस्ति तत्र प्रयोगः, अन्यथा तत्र अनुदात्तत्वं भवति इति तत्र यत् तत्र स्वरभेदः भवति। तदर्थमेव आचार्यः अत्र उदात्तम् इति क्रियते, अन्यथा तत्र तत्र एवं अनुदात्तत्वं भवितुम् अर्हति, तद् मा भवतु इति कृत्वा कपिशब्दस्य तत्र अनुदात्तमपि भवितुम् अर्हति। तद् पदमेकं वर्जयित्वा इति अस्ति। तत्र कश्चन लघवान्ते द्वयोश्च बहवो तत्र फिट् सूत्राणि सन्ति तस्मिन् विषये। तत्र तद् वयम् इदानीम् अत्र चर्चां न कुर्मः। उदात्तविधिः स्वरनिमित्तम् इति इदानीं वयं जानीमः, इदानीम् अवगच्छामः। यदि अधिकविवरणार्थं स्वरप्रक्रिया द्रष्टव्या भवति। स्वरप्रक्रियायाम् अनन्तरं फिट् सूत्राणि इति सन्ति, तेषामपि किञ्चित् द्रष्टव्यं भवति, तदा तद् अवगन्तुं शक्यते।
अहम् इदानीं तदधिकं विवरणं न करिष्यामि। अनुदात्तं पदमेकवर्जम् इति एकः नियमः, तस्य अनुसारम् अनुदात्तत्वं भवितुम् अर्हति। तर्हि तदर्थं स्वरनिमित्तं। तर्हि वृषागप्यादीनाम् उदात्तः ऐकारादेशः भवति। ऐकारादेशः भवति, उदात्तः स्यः अपि भवति इति तस्य आशयः। तेन किं भवति, अग्न्यादिषु पुनः तत्र एतद् दत्तमस्ति, तत्र वृषाकपि शब्दः मध्योदात्तः उदात्तत्वं प्रयोजयति, तस्य प्रयोजनमस्ति। अग्न्यादिषु पुनः अन्तोदात्तेषु स्थानिवद्भावादेव सिद्धम् इति वृषाकपि इत्यत्र तस्य अतीवप्रयोजनमस्ति। अस्तु नाम वृषाकपेः स्त्री इति विग्रहवाक्यं। वृषाकपेः स्त्री इति विग्रहवाक्ये वृषाकपेः स्त्री तयोः स्त्री इत्यर्थे लक्ष्मी पार्वती च इति भवति। तस्मिन् अर्थे अयं प्रयोगः। वृषाकपेः स्त्री मूलशब्दः किं भवति? वृषाकपि वृषाकपि इति मूलशब्दः। तस्मात् अनेन सूत्रेण किं किं भवति? वृषाक इति भवति पकारोत्तर इकारस्य स्थाने ऐकारादेशः भवति। तर्हि पै इति भवति, वृषाकपै इति भवति। पुनः नीपु प्रत्ययः च। तर्हि आयादेशः एचोयवायावः वृषाकपायी इति भवति। वृषाकपायी इति अत्र वृषाकपायी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये वृषाकपायी इति तत्र प्रथमा एकवचनं रूपं। वृषाकपायी इति प्रथमा एकवचनं। तदनन्तरम् अग्रिमं तत्र किमस्ति? अग्निशब्दः। अग्निशब्दं तु वयं जानीमः। अग्निशब्दः, अग्निशब्दात् तत्र किं भवति? अग्नायी इति भवति। अग्नेः स्त्री, अग्नेः स्त्री इत्यर्थे, अग्नेः स्त्री इत्यर्थे तत्र अग्निशब्दात् ऐकारादेशः भवति चेत् अग्नै किं भवति? आ ग न ऐ एवं भवति। ऐ एवं तत्र मुद्रणे कष्टं भवति किञ्चित्, एकक्षणं करिष्यामि। तत्र ऐ करणीयं खलु? अग्नै इति भवति, रैट्।
अग्नै इति भवति, अग्नैषु इति भवति, अग्नै नीप् इति भवति। एवम् अग्नायी इति प्रयोगः, अग्नायी इति भवति। तस्मात् प्रथमा एकवचने अग्नायी इति तत्र भवति। अनन्तरं तत्र अपरः शब्दः अस्ति कुसित इति शब्दः अस्ति। कुसित शब्दः अपि अस्ति, कुसिद इति शब्दः अपि अस्ति, अव्युत्पन्न प्रातिपदिकम् अस्ति। तत्र कुसित शब्दः अहं न स्मरामि कस्मिन्, कुसीद इति शब्दस्य कुसीद इति व्याज इत्यर्थः, यदा इण्ट्रेस्ट् इति भवति खलु तस्य कुसीद इति शब्दः अस्ति। भवन्तः अमरकोशं पश्यन्तु, कुसित तत्र इतोपि अमरकोशम् इति भवतां हस्ते अस्ति, एकवारं पश्यन्तु, तदा अग्रे गच्छामः। कुसित शब्दः, कुसित इति कुसिद इति उभयशब्दमपि अस्ति। कुसित कुसिते अव्युत्पन्न अहं पश्यामि कश्चन देवताविशेषः अस्ति, परन्तु का देवता इति अहं न जानामि। देवताविशेषः अस्ति, तद् मनोरमायाम् अस्ति देवताविशेषः इति। कुसित कुसिते अव्युत्पन्न प्रातिपदिके देवताविशेषस्य नामधेये इति अस्ति। अत्र भवन्तः द्रष्टुं शक्नुवन्ति, अत्र मनोरमायां तत्र अस्ति। तत्र कुसित ताते ततः नीप् ऐकारश्च अन्तादेशः इति तस्य तत्र एवमस्ति। कुसित शब्दः ह्रस्वमध्यः न तु दीर्घमध्यः इति अस्ति। कुसित शब्दः ह्रस्वमध्ये सिद इति सि इति ह्रस्वः, दीर्घान्त शब्दः अपि अस्ति, सः अत्र विवक्षितः नास्ति। कुसीद इति अस्ति, सः न भवति अत्र। तत् स्वरनिमित्तं स्वरविषयकचर्चा अस्ति। तत्र किञ्चित् देवताविशेषस्य वाचकत्वम् अस्ति तस्य। तत्र कुसीद शब्दस्य भिन्नः अर्थः अस्ति। कुसीद शब्दस्य किं भवति? कुसीद शब्दस्य व्याजः इत्यर्थः। व्याजम् इत्युक्ते किं भवति? यदा धनम् इत्यादिकं दत्वा वयम् इण्ट्रेस्ट् इति वदति खलु, तस्य कुसीद इति शब्दः। अर्थशास्त्रे सर्वं कुसीद शब्दस्य प्रयोगः अस्ति। मनुस्मृतौ, स्मृतिग्रन्थेषु, अर्थशास्त्रादिषु कुसीद शब्दः अस्मिन् अर्थे प्रयुक्तः अस्ति। तर्हि तत्र परन्तु अत्र देवताविशेषः अस्ति। देवताविशेषः अस्ति इति कृत्वा तत्र किं भवति? के शब्दाः भवन्ति? कुसीद शब्दस्य तत्र कुसितायि, कुसिदायि इति शब्दः। वारं वारं नेट् समस्या। तत्र कुसित शब्दात् कुसितायि, कुसितकारस्य स्थाने ऐकारादेशः, कुसितै इ आयादेशे कुसितायि पूर्वमुक्तप्रकारेण। कुसित शब्दात् अपि अन्तिमाकारस्य स्थाने ऐकारादेशः, कुसिदै इ कुसिदायि आयादेशे। कुसित शब्दः ह्रस्वमध्यः न तु दीर्घमध्यः इत्यपि उक्तं। तत्र कुसित शब्दः ह्रस्वमध्यः अस्ति, न तु दीर्घमध्यः इति उक्तम्। अग्रिमं सूत्रं मनोरौवा इति अग्रिमं सूत्रम्। मनोरौवा, मनुशब्दस्य मनोरौच इति उक्तं। मनोरौच, औच औकारादेशः। मनोरौ वा इति, तत्र किञ्चित् मनोरौ
अत्र किञ्चित् मुद्रणदोषः अस्ति। मनो अनन्तरं रौ अनन्तरं वा इति अस्ति। वस्तुतः अत्र समस्त मनोरौ इति अस्ति। मनोरौ, मनोः औ इति पदच्छेदः करणीयः। अत्र यदा मम डिस्प्ले यत् PDF अस्ति तत्र कश्चन दोषः अस्ति, परन्तु वस्तुतः एवं पठनीयं, मनोरौ वा इति अस्ति। तदेव तत्र पदच्छेदः मनोः औ, औ इति प्रथमा एकवचनं, मनुशब्दः तस्य स्त्री इत्यर्थे औकारादेशः भवति विकल्पेन, औकारादेशः भवति विकल्पेन। यदा वैकल्पिकमस्ति विकल्पेन औकारादेशः भवति। यदि ङीप् प्रत्ययः च उदात्त स्यात्, अनन्तरं पूर्वसूत्रात् उदात्त इकारस्य अनुवृत्तिः अस्ति, तर्हि वैकल्पिकमस्ति। यदि मनुशब्दस्य औकारादेशः स्यात् उदात्त ऐकारस्य वा स्यात्, उभयतापि भवति। ऐ उदात्तः इति वर्तते। तर्हि मनुशब्दात् स्त्रियां ङीप् प्रत्ययः भवति, औकारस्य अन्तादेशः ऐकारस्य उदात्तः इति भवति। अर्थात् एवमेवं तस्य अर्थात् ऐकारः अन्तादेशः भवति इत्यपि अस्ति, औकारः अन्तादेशः भवति इत्यपि अस्ति। तेन कारणेन तत् वैकल्पिकमस्ति। तेन किं भवति, विकल्पेन औकारादेशे मनावि इति रूपं भवति, विकल्पेन ऐकारादेशे मनायि इति रूपं भवति, ऐकारादेशानन्तरम् औकारादेश भावपक्षे मनुः इति रूपं भवति। मनु इति शब्दः मनोः स्त्री इत्यर्थे, मनोः स्त्री, मनोः स्त्री इत्यर्थे कथं भवति, मनोः स्त्री मूलशब्दः मनु, मनु इति मूलशब्दः। तर्हि औकारादेशः भवति चेत् किं भवति, औकारादेशः भवति चेत् मनौ अनन्तरं ङीप् प्रत्ययः औ इत्यस्य आवादेशः। तर्हि मनाव इ मनावि इति एकं प्रातिपदिकं। तस्मात् सुप्रत्यये, सुप्रत्यये मनावि, सुप्रत्ययस्य लोपे मनावि इति प्रथमा एकवचनं। द्वितीयं रूपं मनुशब्दस्य ऐकारादेशे मनै इति भवति, तस्मात् ङीप्। ऐकारस्य आयादेशे म ना इ इति भवति, तस्मात् सुप्रत्ययः। तर्हि सुप्रत्ययस्य लोपे मनायि इति प्रथमा एकवचनं। यदि ऐकारादेशः अपि नास्ति, औकारादेशः अपि नास्ति, तर्हि मनुः इति तृतीयं रूपं। तर्हि मनावि, मनायि, अनन्तरं मनुः इति तत्र त्रीणि रूपाणि सन्ति एतस्य मनोः स्त्री। अग्रे तत्र अग्रिमं सूत्रमस्ति, वर्णाद् अनुदात्तात् तोपथात् तो नः इति सूत्रम्। वर्णाद् अनुदात्तात् तोपथात् तो नः, वर्णाद् अनुदात्तात् तोपथात् तः नः इति पदच्छेदः। पश्यतु, अत्र पदच्छेदः दत्तः अस्ति। एवमस्ति। तर्हि तत्र अनुदात्तात्, वर्णात् अनुदात्तात् तकारः उबधायाम् अस्ति इति तोपथः। उबधायां यत्र तकारः भवति तोपथः इति, उबधास्थाने तकारः भवति चेत् तोपथः, तदेव त उपधात् पञ्चमी एकवचनं, तः षष्ठी एकवचनं। तत्र यः तकारः भवति तस्य
नकारादेशः विधीयते। न भवति, न ङीप् प्रत्ययः अपि भवति। वैकल्पिकं रूपं वैकल्पिकमस्ति, वा इति पूर्वसूत्रात् अनुवर्तते। अन्वयक्रमः एवं भवति, अनुदात्तात्, तोपथात्, वर्णात्, वर्णात् इत्युक्ते वर्णवाचकात् शब्दात्, वर्णवाचकः कीदृशः वर्णवाचकः भवति? अनुदात्तात्, अनुदात्तात्, अनुदात्तान्त, तोपथात्, तकार उपधायामस्ति तादृश वर्णवाची शब्दात्, वर्णवाची शब्दात् किं भवति? तत्र अनुपसर्जनात् प्रातिपदिकात् विकल्पेन तत्र ङीप् प्रत्ययः भवति। तकारस्य स्थाने नकार आदेशः च भवति। तकारस्य स्थाने नकार, अर्थात् अत्र विधिद्वयम्, तकारस्य नकारादेशः अनन्तरं ङीप् प्रत्ययः च। राइट? तर्हि वार्तिक तत्र काशिकां पश्यामः। वा इति वर्तते, अनुवर्तते, वर्णवाचिनः प्रातिपदिकात् अनुदात्तान्तात् तकारोपथात् वा ङीप् प्रत्ययः भवति, तकारस्य नकारादेशः च इति उक्तम्। तकारस्य नकारादेशः च। तर्हि निमित्तानि कानि कानि? वर्णवाची शब्दः, वर्णवाची प्रातिपदिकम्, अनुदात्तान्तं, तकारोपथम् इति भवति। निमित्तानि एवमेव, वर्णवाची, अनुदात्तान्त, तकारोपथ प्रातिपदिकात्। स्त्रियां ङीप् प्रत्ययः भवति, अन्तिम तकारस्य तत्र तकारस्तोपथ, तकारस्य स्थाने नकारादेशः च। तत्र एकः वर्णः अस्ति, अत्र उदाहरणम् अस्ति, एतदेव तत्रापि अस्ति। वर्णवाची यो अनुदात्तान्तः तोपतः तदन्तात् अनुपसर्जनात् प्रातिपदिकात् वा ङीप् स्यात् तकारस्य नकारादेशश्च इति सिद्धान्तकौमुदी। पश्यतु, वर्णवाची यः अनुदात्तान्तः, पदच्छेदं पश्यतु, अनुदात्तान्तः तोपथः तदन्तात् अनुपसर्जनात् वा ङीप् स्यात् तकारस्य नकारादेशश्च इति। यदि भवन्तः पदच्छेदं न जानन्ति तर्हि तद् लिखित्वा स्थापनीयं भवति। वर्णवाची यः अनुदात्तान्तः तोपथः तदन्तात् अनुपसर्जनात् प्रातिपदिकात् वा ङीप् स्यात् तकारस्य नकारादेशश्च इति भवति। तत्र उदाहरणमस्ति, एनी इति अस्ति। एनी इति प्रयोगः, एनी एत इति अस्ति। श्वेतवर्णः इत्यर्थे, श्वेतवर्णः इत्यर्थे अर्थे कः शब्दः? एत इति शब्दः भवति। एत शब्दः श्वेत इत्यर्थे अस्ति। श्वेत इति अर्थः। वर्णवाची अस्ति, वर्णवाची अस्ति अयं शब्दः। के वर्णाः अत्र भवन्ति? ए त आ इति अस्ति। तर्हि उपधायां तकारः अस्ति, उपधायां तकारः अस्ति, सः अनुदात्तः अस्ति, वर्णवाची शब्दः। तर्हि विकल्पेन अत्र किं भवति? एत आ इति स्थिते तत्र किं किम् अस्ति? ए तकारस्य स्थाने किं भवति? नकारादेशः आ, अनन्तरं ङीप् प्रत्ययः च एवं भवति। तकारस्य स्थाने नकारादेशः विकल्पेन, अनन्तरम् ई प्रत्ययः च विकल्पेन। तर्हि किं भवति? ए न आ इ इति भवति। यस्य इति च इति सूत्रेण अकारलोपः भवति। अकारलोपः भवति चेत् ए न अनन्तरम् ई इति भवति। यस्य इति चेत् अकारलोपः, तर्हि एनी इति प्रातिपदिकं भवति। तस्मात् तत्र सुप्रत्यये, सुप्रत्ययस्य
लोपे एनि इति भवति। इति एकं रूपम्। अन्यथा एत इति अस्ति एव, तर्हि तत्र नीप् प्रत्यय अनन्तरं नकारादेश अभावपक्षे एत अनन्तरं तत्र टाप् प्रत्ययः भवति। टाप् प्रत्ययस्य अनुबन्धलोपे आ इति भवति, तर्हि तत्र सवर्णदीर्घे एता इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य लोपे एता इति भवति। एवं तत्र एतस्य सूत्रस्य अग्रिमविवरणम् इतोपि विवरणमस्ति तत्र, तद् वयं रोहिणी इति अस्ति, रोहितशब्दः, रोहितशब्दात् रोहिता रोहिणी इति शब्दद्वयं भवति। एवं समम्। तत्र फिट् सूत्राणाम् इत्यादि विषये वयम् अग्रिमवर्गे चर्चां कुर्मः। अत्र शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु रामयाः सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। शान्ति शान्ति शान्ति।